हिरण्याक्षं तावद्वरभवधन् वेषणभरं शरन्धं सावर्धे वयसि निज जङ्घ परिबिते भवद्भक्तो कत्वा कबडपडुदीर् नारदमुनि शनैरुषेण अनुजमभिनिन्दं समाया बलं समायाविष्णोर्हरदि भवधेयं वसुमती प्रभो कष्टौ कष्टौ किमितमिति केनापि कथित नाध क्वासौ क्वा स विधिश मुनिना दशितपथ भव मुदगाद् अहो हरण्योऽयं बहुधरे बहुदरे दुर्देर्वेत्यधिसुधो अवज्ञाय भगवत् महे दृष्ट्वा दंष्ट्रा शिरसि सखितां श्वेतभगसा पयोवाधाय प्रसभम् उदयुध मृधविदो <Sessizos> कथा पाणो धैत्ये त्वमभिः ब्रीहिदोन्नधो नियुतेन क्रीड प्रभोत्कृष्टबियथा लो गौ सुख्यान् मिलति सुहृसङ्घे प्रथमा वो दात्र जगदिशे कदोन्वर्देदस्मिन् ताव खलु कदाया दिधि भुवो कथाधा भूमौ जडि था ताया महबों मृदुस्मेरा स्वुजगुलूलशन महाशक्रों कदानिष शोदौ कालप्रदिमऋषि दैत्ये विसृजति त्वयि सिन्धत्येन करखलितशक्रप्रहडत् समारुष्टा मोष्ट्या च खलु विदुतौ स्वां समधना कलम् माये माया त्वयि किल जगन्मोगनगरी भवशक्र ज्योतिष्गणलवनिपाधेन विधुते तथो माया शक्रे विधथ खनरोषान्त मनसो करिष्टामि ष्टि प्रहृदि ध सुरौ कराग्रेण स्वेन श्रवणपदमूले निरभी महाकाय सोऽयं तव करसरोज प्रमथितो कलत्रक्तो वक्त्रात् अबदतृषुभिः श्लाघितः ती तथा त्वा मुत्तामप्रमथपरविद्योदि हृदय मुरीन्द्रशाखभि स्तुभिरनुवन् अत्वरदनु त्वशीशं धोरोमस् अभिकुशघनश्च सक्षुषिकृतम् चतुर्षधारौ ग्रहा त्रुतविवधरे शोधरगिटग्रहाजेह्वायाम्भे दे परपुरुषकलेशसमस विभो सोमो वीर्यं वरद कलदेशेभ्युपसद मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदिदमन महीयस्या मूर्त्या विमलधरकीर्त्याविलसन् स्वधिष्ण्य सुखरसविहारी मधुरे प निरुंध्या रोगम में सगलम अभिवादालय पते निरुंध्या रोगम में सगलम अभिवादालय पते